अथ 33 सर्गः। ततः शूर्पणखादीना रावणम् लोकरावणम् अमात्यमध्ये सङ्क्रुद्धा परुषम् वाक्यमब्रवीत्। प्रमत्तः कामभोगेषु स्वैरवृत्तो निरङ्कुशः समुत्पन्नम् भयम् घोरम् बोद्धव्यम् नावबुध्यसे। सक्तम् ग्राम्येषु भोगेषु कामवृत्तम् महीपतिम् लुब्धम् न बहुमन्यन्ते श्मशानाग्निरिव प्रजाः। स्वयम् कार्याणि यः कालेनानुतिष्ठति पार्थिवः स तु वै सह राज्येन तैश्च कार्यैर्विनश्यति। अयुक्तचारम् दुर्दर्शमस्वाधीनम् नराधिपम् वर्जयन्ति नरादूरान्नदीपङ्कमिव द्विपाः। येन रक्षन्ति विषयमस्वाधीनम् नराधिपाः तेन वृद्ध्या प्रकाशन्ते गिरयः सागरे यथा। आत्मवद्भिर्विगृह्यत्वम् देवगन्धर्वदानवैः अयुक्तचारश्चपलः कथम् राजा भविष्यसि। त्वम् तु बालस्वभावश्च बुद्धिहीनश्च राक्षसा ज्ञातव्यम् तन्न जानीषे कथम् राजा भविष्यसि। येषाम् चाराश्च कोशश्च नयश्च जयताम्बरा अस्वाधीना नरेन्द्राणाम् प्राकृतैस्ते जनैः समाः। यस्मात् पश्यन्ति दूरस्थान् सर्वानर्थान् नराधिपाः चारेण तस्मादुच्यन्ते राजानो दीर्घचक्षुषः। अयुक्तचारम् मन्ये त्वाम् प्राकृतैः सचिवैर्युतः स्वजनम् च जनस्थानम् निहतम् नावबुध्यसे। 14 सहस्राणि रक्षसाम् भीमकर्मणा हतान्येकेन रामेण खरश्च सह दूषणः। ऋषीणामभयम् दत्तम् कृतक्षेमाश्च दण्डकाः धर्षितम् च जनस्थानम् रामेणाक्लिष्टकारिणा। त्वम् तु लुब्धः प्रमत्तश्च पराधीनश्च राक्षसा विषये स्वे समुत्पन्नम् यद्भयम् नावबुध्यसे। तीक्ष्णमल्पप्रदातारम् प्रमत्तम् गर्वितम् शठम् व्यसने सर्वभूतानि नाभिधावन्ति पार्थिवम्। अतिमानिनमग्राह्यमात्मसम्भावितम् नरम् क्रोधनम् व्यसने हन्ति स्वजनोऽपि नराधिपम्। नानुतिष्ठति कार्याणि भयेषु न बिभेति च। क्षिप्रम् राज्याच्युतो दीनस्तृणैस्तुल्यो भवेदिह। शुष्ककाष्ठैर्भवेत् कार्यम् लोष्ठैरपि च पांसुभिः। न तु स्थानात् परिभ्रष्टैः कार्यम् स्याद्वसुधाधिपैः। उपभुक्तम् यथा वासस्रजो वा मृदिता यथा। एवम् राज्यात् परिभ्रष्टः समर्थोऽपि निरर्थकः। अप्रमत्तश्च यो राजा सर्वज्ञो विजितेन्द्रियः। कृतज्ञो धर्मशीलश्च स राजा तिष्ठते चिरम्। नयनाभ्याम् प्रसुप्तो वा जागर्ति नयचक्षुषा। व्यक्तक्रोधप्रसादश्च स राजा पूज्यते जनैः। त्वम् तु रावण दुर्बुद्धिर्गुणैरेतैर्विवर्जितः। यस्य ते विदितश्चारैरक्षसाम् सुमहान् वधः। परावमन्ता विषयेषु सङ्गवान्न देशकालप्रविभागतत्त्ववित्। अयुक्तबुद्धिर्गुणदोषनिश्चये विपन्नराज्यो न चिराद्विपत्स्यसे। इति स्वदोषान् परिकीर्तितांस्तया समीक्ष्य बुद्ध्या क्षणदाचरेश्वरः। धनेन दर्पेण बलेन चान्वितो विचिन्तयामास चिरम् स रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 33 सर्गः।